अथैकोनसप्ततितमोऽध्यायः। श्रीशुक उवाच। नरकं निहतं श्रुत्वा तथोद्वाहं च योषितां कृष्णेनैकेन बह्वीनां तद्दिदृक्षु स्म नारदः। चित्रं बतैतदेकेन वपुषा युगपत्पृथक् गृहेषु द्व्यष्टसाहस्रं स्त्रिय एक उदावहत्। इत्युत्सुको द्वारवतीं देवर्षिर्द्रष्टुमागमत्। पुष्पितोपवनारामद्विजालिकुलनादिताम् उत्फुल्लेन्दिवराम्भोज कहलारकुमुदोत्पलैः छुरितेषु सरस्सूच्चैः कूजितां हंससारसैः प्रासादलक्षैर्नवभिर्जुष्टां स्फाटिकराजतैः महामरकतप्रख्यैः स्वर्णरत्नपरिच्छदैः विभक्तरथ्या पथचत्वरापणैः शालासभाभिरुचिरां सुरालयैः संसिक्तमार्गाङ्गणवीथिदेहलिं पतत्पताकाध्वजवारितातपां तस्यामन्तःपुरं श्रीमदर्चितं सर्वधिष्ण्यपैः हरेः स्वकौशलं यत्र त्वष्ट्रा कार्त्स्न्येन दर्शितं तत्र षोडशभिः सद्मसहस्रैः समलङ्कृतं विवेशैकतमं शौरेः पत्नीनां भवनं महत् विष्टब्धं विद्रुमस्तम्भैर्वैदूर्यफलकोत्तमैः इन्द्रनीलमयैः कुड्यैर्जगत्या चाहतत्विषा वितानैर्निर्मितैस्त्वष्ट्रा मुक्तादामविलम्बिभिः दान्तैरासनपर्यङ्कैर्मण्योत्तमपरिष्कृतैः दासीभिर्निष्ककण्ठीभिः सुवासोभिरलङ्कृतं पुंभिः सकञ्चुकोष्णीश सुवस्त्रमणिकुण्डलैः रत्नप्रदीपनिकरद्युतिभिर्निरस्तध्वान्तं विचित्रवलभीषु शिखण्डिनोऽङ्ग नृत्यन्ति यत्र विहिता गुरुधूपमक्षैर्निर्यान्तमीक्ष्य घनबुद्धय उन्नदन्तः तस्मिन् समानगुणरूपवयस्सुवेश दासी सहस्रयुतयानुसवं गृहिण्या विप्रो ददर्श चमरव्यजनेन रुक्मदण्डेन सात्वतपतिं परिवीजयन्त्या तं सन्निरीक्ष्य भगवान् सहसोत्थितः श्रीपर्यङ्कतः सकलधर्मभृतां वरिष्ठः आनम्यपादयुगलं शिरसा किरीटजुष्टेन साञ्जलिरविविशदासने स्वे तस्यावनिज्यचरणौ तदपस्वमूर्ध्ना बिभ्रज्जगद्गुरुतरोऽपि सतां पतिर्हि ब्रह्मण्यदेव इति यद्गुणनामयुक्तं तस्यैव यच्चरणशौचमशेषतीर्थं सम्पूज्य देव ऋषिवर्यमृषिः पुराणो नारायणो नरसखो विधिनोदितेन वाण्याभिभाष्यमितयामृतमिष्टया तं प्राह प्रभो भगवते करवामहे किम्। नारद उवाच। नैवाद्भुतं त्वयि विभोऽखिललोकनाथे मैत्रीजनेषु सकलेषु दमःखलानां निःश्रेयसाय हि जगत्स्थितिरक्षणाभ्यां स्वैरावतार उरुगाय विदाम सुष्ठु दृष्टं तवाङ्घ्रियुगलं जनतापवर्गं ब्रह्मादिभिर्हृदि विचिन्त्य मगाधबोधैः संसारकूपपतितोत्तरणावलम्बं ध्यायंश्चराम्यनुगृहाण यथा स्मृतिः स्यात् ततोऽन्यदा विशद्गेहं कृष्णपत्न्याः स नारदः योगेश्वरेश्वरस्याङ्गयोगमायाविवित्सया दिव्यन्तमक्षैस्तत्रापि प्रियया चोद्धवेन च पूजितः परया भक्त्या प्रत्युत्थानासनादिभिः पृष्टश्चाविदुषेवासौ कदा यातो भवानिति क्रियते किं नु पूर्णानामपूर्णैरस्मदादिभिः अथापि ब्रूहि नो ब्रह्मन् जन्मैतच्छोभनं कुरु स तु विस्मित उत्थाय तूष्णीमन्यदगाद्गृहं तत्राप्यचष्ट गोविन्दं लालयन्तं सुतान् शिशून् ततोऽन्यस्मिन् गृहे पश्यन् मज्जनाय कृतोद्यमं जुह्वन्तं च वितानाग्नीन् यजन्तं पञ्चभिर्मखैः भोजयन्तं द्विजान् क्वापि भुञ्जानमवशेषितं क्वापि सन्ध्यामुपासीनं जपन्तं ब्रह्मवाग्यतम् एकत्र चासि चर्मभ्यां चरन्तमसि वर्त्मसु अश्वैर्गजैरथैः क्वापि विचरन्तं गदाग्रजं क्वचिच्छयानं पर्यङ्के स्तूयमानं च वन्दिभिः मन्त्रयन्तं च कस्मिंश्चिन्मन्त्रिभिश्चोद्धवादिभिः जलक्रीडारतं क्वापि वारमुख्याबलावृतं कुत्रचिद्विजमुख्येभ्यो ददतं गास्वलङ्कृताः इतिहासपुराणानि शृण्वन्तं मङ्गलानि च हसन्तं हास्यकथया कदाचित् प्रियया गृहे क्वापि धर्मं सेवमानम् अर्थकामौ च कुत्रचित् ध्यायन्तमेकमासीनं पुरुषं प्रकृतेः परं
शुश्रूषन्तं गुरून् क्वापि कामैर्भोगैः सपर्यया कुर्वन्तं विग्रहं कैश्चित् सन्धिं चान्यत्र केशवम् कुत्रापि सह रामेण चिन्तयन्तं सतां शिवं पुत्राणां दुहितॄणां च काले विद्युपयापनं दारैर्वरैस्तत्सदृशैः कल्पयन्तं विभूतिभिः प्रस्थापनोपानयनैरपत्यानां महोत्सवान् वीक्ष्य योगेश्वरेशस्य येषां लोका विसिस्मिरे यजन्तं सकलान् देवान् क्वापि क्रतुभिरूर्जितैः पूर्तयन्तं क्वचिद्धर्मं कूपाराममठादिभिः चरन्तं मृगयां क्वापि हयमारुह्य सैन्धवं घ्नन्तं ततः पशून्मेध्यान् परीतं यदुपुङ्गवैः अव्यक्तलिङ्गं प्रकृतिष्वन्तः पुरगृहादिषु क्वचिच्चरन्तं योगेशं तत्तद्भावबुभुत्सया अथोवाच हृषीकेशं नारदः प्रहसन्निव योगमायोदयं वीक्ष्य मानुषीमीयुषो गतिं विदामयोगमायास्ते दुर्दर्शा अपि मायिनां योगेश्वरात्मन्निर्भाता भवत्पादनिषेवया अनुजानीहि मां देवलोकांस्ते यशसा प्लुतान् पर्यटामि तवोद्गायन् लीलां भुवनपावनीं। श्रीभगवानुवाच ब्रह्मन् धर्मस्य वक्ताहं कर्ता तदनुमोदिता तच्छिक्षयन् लोकमिममास्थितः पुत्रमाखिदः। श्रीशुक उवाच इत्याचरन्तं सद्धर्मान् पावनान् गृहमेधिनां तमेव सर्वगेहेषु सन्तमेकं ददर्शः कृष्णस्यानन्तवीर्यस्य योगमाया महोदयं मुहुर्दृष्ट्वा ऋषिरभूद्विस्मितो जातकौतुकः इत्यर्थकामधर्मेषु कृष्णेन श्रद्धितात्मना सम्यक् सभाजितः प्रीतस्तमेवानुस्मरन् ययौ एवं मनुष्यपदवीमनुवर्तमानो नारायणोऽखिलभवाय गृहीतशक्तिः रेमेऽङ्गषोडशसहस्रवराङ्गनानां सव्रीडसौहृदनिरीक्षणहासजुष्टः यानीह विश्वविलयोद्भववृत्तिहेतुः कर्माण्यनन्यविषयाणि हरिश्चकार यस्त्वङ्गगायति शृणोत्यनुमोदते वा भक्तिर्भवेद्भगवति ह्यपवर्गमार्गे। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णगार्हस्थ्यदर्शनं नाम 59तमोऽध्यायः।